ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य नवमः पाठः। नवमः अकारान्तः पुल्लिङ्गः नवमशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। नवमः विशेषणं पाठः विशेष्यः। नवानां पूरणः नवमः नववा पाठ। द्वयोः कलहे तृतीयस्य लाभः। द्वयोः सर्वनामपुल्लिङ्ग द्विशब्दः षष्ठी विभक्तिः द्विवचनं। कलहे अकारान्तः पुल्लिङ्गः कलह शब्दः सप्तमी विभक्तिः एकवचनं। तृतीयस्य अकारान्तः पुल्लिङ्गः तृतीयशब्दः षष्ठी विभक्तिः एकवचनं। लाभः अकारान्तः पुल्लिङ्गः लाभशब्दः प्रथमा विभक्तिः एकवचनं। दो के झगड़े में तीसरे का लाभ। अथैकस्मिन् ग्रामे वसतां कौचित् बिडालौ। अथ अव्ययः एकस्मिन् सर्वनाम पुल्लिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं। ग्रामे अकारान्तः पुल्लिङ्गः ग्रामशब्दः सप्तमी विभक्तिः एकवचनं। अवसतां वस निवासी धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। कौचित् अव्ययः। बिडालौ अकारान्तः पुल्लिङ्गः बिडालशब्दः प्रथमा विभक्तिः द्विवचनम्। एकस्मिन् विशेषणं ग्रामे विशेष्यः। कौचित् विशेषणं बिडालौ विशेष्यः। किसी गांव में कोई दो बिल्ले रहे। मित्रभावं प्राप्तौ तौ बहुश एकत्राचरताम्। मित्रभावम् अकारान्तः पुल्लिङ्गः मित्रभावशब्दः द्वितीया विभक्तिः एकवचनं। प्राप्तौ अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः द्विवचनं। तौ सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः द्विवचनं। बहुशः अव्ययः एकत्र अव्ययः अचरतां चरगति भक्षणयोः धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। मित्रस्य भावः मित्रभावः तं मित्रभावम्। मित्रत्व को प्राप्त हुए वे दोनों बहुत बार एक स्थान पर घूमे। कदाचित् भक्ष्यं किंचित् प्राप्तुं यतमानौ किमपि गृहमागतौ तौ मार्जारौ। कदाचित् अव्ययः भक्ष्यम् अकारान्तः नपुंसकलिङ्ग भक्ष्य शब्दः द्वितीया विभक्तिः एकवचनं। किंचित् अव्ययः प्राप्तुम् अव्ययः। यतमानौ अकारान्तः पुल्लिङ्गः यतमानशब्दः प्रथमा विभक्तिः द्विवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनम्। अपि अव्ययः गृहम् अकारान्तः नपुंसकलिङ्ग गृहशब्दः द्वितीया विभक्तिः एकवचनम्। आगतौ अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः द्विवचनं। तौ सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः द्विवचनं। मार्जारौ अकारान्तः पुल्लिङ्गः मार्जारशब्दः प्रथमा विभक्तिः द्विवचनं। यतमानौ आगतौ तौ विशेषणानि मार्जारौ विशेष्यः। किसी समय कुछ खाने के पदार्थ को प्राप्त करने के लिए प्रयत्न कर रहे वे दोनों बिल्ले किसी घर में आए। तत्र च निभृतमन्तः प्रविश्य ताभ्यां दृष्टः पृथुलो मोदकः। तत्र अव्ययः च अव्ययः निभृतम् अव्ययः अन्तः अव्ययः प्रविश्य अव्ययः ताभ्यां सर्वनामपुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः द्विवचनं। दृष्टः अकारान्तः पुल्लिङ्गः दृष्टशब्दः प्रथमा विभक्तिः एकवचनं। पृथुलः अकारान्तः पुल्लिङ्गः पृथुलशब्दः प्रथमा विभक्तिः एकवचनं। मोदकः अकारान्तः पुल्लिङ्गः मोदकशब्दः प्रथमा विभक्तिः एकवचनं। दृष्टः पृथुलः विशेषणे मोदकः विशेष्यः। पृथुत्वम् अस्यास्ति इति पृथुलः। और वहाँ चुपचाप अंदर प्रवेश करके उन दोनों के द्वारा एक बड़ा लड्डू देखा गया। निर्जनं तत् स्थलं वीक्ष्य सत्वरं तयोरन्यतरो बिडालस्तं मोदकं मुखेन धृतवान्। निर्जनम अकारान्तः नपुंसकलिंग निर्जन शब्दः द्वितीया विभक्तिः एकवचनं तत् सर्वनाम
निर्जनम अकारान्तः नपुंसकलिंग निर्जन शब्दः द्वितीया विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं स्थलम अकारान्तः नपुंसकलिंग स्थल शब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः सत्वरम अव्ययः तयोः सर्वनाम पुल्लिंग तत् शब्दः सप्तमी विभक्तिः द्विवचनम् अन्यतरः अकारान्तः पुल्लिंगः अन्यतर शब्दः प्रथमा विभक्तिः एकवचनं बिडालः अकारान्तः पुल्लिंगः बिडाल शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः द्विवचनं मोदकम् अकारान्तः पुल्लिंगः मोदक शब्दः द्वितीया विभक्तिः एकवचनं मुखेन अकारान्तः नपुंसकलिंग मुख शब्दः तृतीया विभक्तिः एकवचनं धृतवान् तकारान्तः पुल्लिंगः धृतवत् शब्दः प्रथमा विभक्तिः एकवचनं निर्जनं तत् विशेषणे स्थलं विशेष्यः अन्यतरः विशेषणं बिडालः विशेष्यः तं विशेषणं मोदकं विशेष्यः द्वयोर्मध्ये एकः अन्यतरः एकांत उस स्थल को देखकर उन दोनों में से एक बिल्ला शीघ्र उस मोदक को मुख से पकड़ा ततः उद्याने विविक्तं किमपि स्थलं स्थानं गच्छाव इत्युक्त्वा तौ सत्वरं बहिः पलायितौ ततः अव्ययः उद्याने अकारान्तः नपुंसकलिंग उद्यान शब्दः सप्तमी विभक्तिः एकवचनं विविक्तम् अकारान्तः नपुंसकलिंग विविक्त शब्दः द्वितीया विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिंग किं शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः स्थानम् अकारान्तः नपुंसकलिंग स्थान शब्दः द्वितीया विभक्तिः एकवचनं गच्छावः गमलृ गतौ धातुः लट्लकार उत्तमपुरुषः द्विवचनम् इति अव्ययः उक्त्वा अव्ययः तौ सर्वनामपुल्लिंग तत् शब्दः प्रथमा विभक्तिः द्विवचनं सत्वरम् अव्ययः बहिः अव्ययः पलायितौ अकारान्तः पुल्लिंगः पलायित शब्दः प्रथमा विभक्तिः द्विवचनं विविक्तं किं विशेषणे स्थानं विशेष्यः विविचन्ति जनाः अत्र इति विविक्तं तत् विविक्तम् उसके बाद बगीचे में एकांत किसी स्थान को जाते हैं ऐसा कहकर वे दोनों शीघ्र बाहर भाग गए तत्र शीतलायां छायायाम् उपविश्य मोदकं विभक्तुं तौ प्रारभेताम् तत्र अव्ययः शीतलायाम् आकारान्तः स्त्रीलिंगः शीतला शब्दः सप्तमी विभक्तिः एकवचनं छायायाम् आकारान्तः स्त्रीलिंगः छाया शब्दः सप्तमी विभक्तिः एकवचनम् उपविश्य अव्ययः मोदकम् अकारान्तः पुल्लिंगः मोदक शब्दः द्वितीया विभक्तिः एकवचनं विभक्तुम् अव्ययः तौ सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः द्विवचनं प्रारभेताम् प्रपूर्वक रभराभस्य धातुः लङ्लकार प्रथमपुरुषः द्विवचनं शीतलायां विशेषणं छायायां विशेष्यः वहाँ शीतल छाया में बैठकर वे दोनों लड्डू को टुकड़े करना प्रारंभ किया पार्श्वयोर धृत्वा आकृष्टो द्विधा भूतः स मोदकः पार्श्वयोः अकारान्तः पुल्लिंगः पार्श्व शब्दः सप्तमी विभक्तिः द्विवचनं धृत्वा अव्ययः आकृष्टः अकारान्तः पुल्लिंगः आकृष्ट शब्दः प्रथमा विभक्तिः एकवचनं द्विधा भूतः अकारान्तः पुल्लिंगः द्विधा भूत शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं मोदकः अकारान्तः पुल्लिंगः मोदक शब्दः प्रथमा विभक्तिः एकवचनं आकृष्टः द्विधा भूतः सः विशेषणानि मोदकः विशेष्यः अद्विधः द्विधा संपन्नः द्विधा भूतः खाक में रखकर खींचा गया वह लड्डू दो भाग में हो गया उभाभ्याम अपि बिडालाभ्याम
प्राप्तं मोदकस्य खण्डम् एकैकम् उभाभ्यां सर्वनामपुल्लिंग उभशब्दः तृतीया विभक्तिः द्विवचनम् अपि अव्ययः बिडालाभ्याम् अकारान्तः पुल्लिंगः बिडालशब्दः तृतीया विभक्तिः द्विवचनं प्राप्तम् अकारान्तः नपुंसकलिंग प्राप्तशब्दः प्रथमा विभक्तिः एकवचनं मोदकस्य अकारान्तः पुल्लिंगः मोदकशब्दः षष्ठी विभक्तिः एकवचनं खण्डम् अकारान्तः पुल्लिंगः खण्डशब्दः द्वितीया विभक्तिः एकवचनम् एकैकम् अकारान्तः खण्डम् अकारान्तः पुल्लिंगः खण्डशब्दः द्वितीया विभक्तिः एकवचनम् एकैकम् अकारान्तः पुल्लिंगः एकैकशब्दः द्वितीया विभक्तिः एकवचनम् उभाभ्यां विशेषणं बिडालाभ्यां विशेष्यः एकैकं विशेषणं खण्डं विशेष्यः। दोनों भी बिल्लियों के द्वारा लड्डू के एक एक टुकड़ा प्राप्त किया गया। प्रथमो बिडालः अपि जातौ समानो विभागौ अपि अव्ययः जातौ अकारान्तः पुल्लिंगः जातशब्दः प्रथमा विभक्तिः द्विवचनं समानौ अकारान्तः पुल्लिंगः समानशब्दः प्रथमा विभक्तिः द्विवचनं विभागौ अकारान्तः पुल्लिंगः विभागशब्दः प्रथमा विभक्तिः द्विवचनं। जातौ समानो विशेषणे विभागौ विशेष्यः। क्या दोनों समान टुकड़े हुए? द्वितीयो बिडालः नहीं मदीयो भागो अल्पतरस्त्वदीयात् भागात्। मदीयः अकारान्तः पुल्लिंगः मदीयशब्दः प्रथमा विभक्तिः एकवचनं भागः अकारान्तः पुल्लिंगः भागशब्दः प्रथमा विभक्तिः एकवचनम् अल्पतरः अकारान्तः पुल्लिंगः अल्पतरशब्दः प्रथमा विभक्तिः एकवचनं त्वदीयात् अकारान्तः पुल्लिंगः त्वदीयशब्दः पंचमी विभक्तिः एकवचनं भागात् अकारान्तः पुल्लिंगः भागशब्दः पंचमी विभक्तिः एकवचनं। मदीयः विशेषणं भागः विशेष्यः अल्पतरः विशेषणं त्वदीयात् विशेषणं भागात् विशेष्यः। मम इदं मदीयः मेरा भाग मेरा टुकड़ा तेरे टुकड़े से छोटा है। तत् किंचित देहि मह्यम तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं किंचित अव्ययः देहि डुदाय दाने धातुः लोट् लकार मध्यमपुरुषः एकवचनं मह्यम सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनं। वह मुझे थोड़ा दो प्रथमः बिडालः नैतत् शक्यम् अधुना न अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं शक्यम् अकारान्तः नपुंसकलिंग शक्य शब्दः प्रथमा विभक्तिः एकवचनं अधुना अव्ययः। अब यह संभव नहीं त्वयैवाकृष्टः स शकलो मया च एषः। त्वया सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः आकृष्टः अकारान्तः पुल्लिंगः आकृष्ट शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं शकलः अकारान्तः पुल्लिंगः शकल शब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं च अव्ययः एषः सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। आकृष्टः सः विशेषणे शकलः विशेष्यः। तेरे द्वारा ही वह टुकड़ा खींचा गया और मेरे द्वारा यह। नाहं दास्यामि स्वल्पमपि तुभ्यं मामकीनादंशात् न अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं दास्यामि डुदाय दाने धातुः लृट् लकार उत्तमपुरुषः एकवचनं स्वल्पम् अकारान्तः पुल्लिंगः स्वल्पशब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः तुभ्यं सर्वनाम युष्मत् शब्दः चतुर्थी विभक्तिः एकवचनं मामकीनात् अकारान्तः पुल्लिंगः मामकीन शब्दः पंचमी विभक्तिः एकवचनम् अंशात् अकारान्तः पुल्लिंगः अंश शब्दः पंचमी विभक्तिः एकवचनं। मम इदं मामकीनः। मेरे टुकड़े से तुझे मैं थोड़ा भी नहीं दूंगा।
द्वितीयः बिडालः कथं न यच्छसि कथम अव्ययः न अव्ययः यच्छसि दान दाने धातुः लट लकार मध्यम पुरुषः एकवचनम। कैसे नहीं देते हो? त्वत्तो अपहरामि तम बलात् त्वत्तः अव्ययः अपहरामि अपपूर्वक ह्रीं हरणे धातुः लट लकार उत्तम पुरुषः एकवचनम तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम बलात् अकारान्तः नपुंसकलिंग बलशब्दः पंचमी विभक्तिः एकवचनम। उसको तेरे से बलपूर्वक हरता हूँ। प्रथमः बिडालः मयैव प्रथमं दृष्टो मोदकः आनीतश्च अत्र मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः प्रथमम् अकारान्तः नपुंसकलिंग प्रथम शब्दः प्रथमा विभक्तिः एकवचनं दृष्टः अकारान्तः पुल्लिंगः दृष्टशब्दः प्रथमा विभक्तिः एकवचनं मोदकः अकारान्तः पुल्लिंगः मोदकशब्दः प्रथमा विभक्तिः एकवचनम् आनीतः अकारान्तः पुल्लिंगः आनीतशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः अत्र अव्ययः। दृष्टः आनीतः विशेषणे मोदकः विशेष्यः। मेरे द्वारा ही पहले लड्डू देखा गया और यहाँ लाया गया। तदर्थम किंचित अधिकम प्राप्तुम अर्हामि। तदर्थम अव्ययः किंचित अव्ययः अधिकम अकारान्तः नपुंसकलिंग अधिक शब्दः द्वितीया विभक्तिः एकवचनं प्राप्तुम अव्ययः अर्हामि अर्ह पूजायां धातुः लट्लकार उत्तम पुरुषः एकवचनम्। उसके लिए मैं थोड़ा अधिक प्राप्त कर सकता हूँ। द्वितीयः बिडालः मया च रक्षितो द्वारदेशः मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं च अव्ययः रक्षितः अकारान्तः पुल्लिंगः रक्षितशब्दः प्रथमा विभक्तिः एकवचनं द्वारदेशः अकारान्तः पुल्लिंगः द्वारदेशशब्दः प्रथमा विभक्तिः एकवचनं रक्षितः विशेषणं द्वारदेशः विशेष्यः। और मेरे द्वारा द्वार की रक्षा की गई। तेनैवात्रागतस्त्वं विश्रब्धं तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः अत्र अव्ययः आगतः अकारान्तः पुल्लिंगः आगतशब्दः प्रथमा विभक्तिः एकवचनं त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं विश्रब्धम् अव्ययः। उसी से यहाँ तुम चुपचाप आए हो। ततः समभागमेव अहं ग्रहीष्यामि ततः अव्ययः समभागम् अकारान्तः पुल्लिंगः समभागशब्दः द्वितीया विभक्तिः एकवचनम् एव अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं ग्रहीष्यामि गृहु ग्रहणे धातुः लृट् लकार उत्तम पुरुषः एकवचनं। मैं समभाग ही स्वीकार करूँगा। इति ब्रुवतोस्तयोः कलहः संजातः। इति अव्ययः ब्रुवतोः तकारान्तः पुल्लिंगः ब्रुवत् शब्दः षष्ठी विभक्तिः द्विवचनं तयोः सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः द्विवचनं कलहः अकारान्तः पुल्लिंगः कलह शब्दः प्रथमा विभक्तिः एकवचनं संजातः अकारान्तः पुल्लिंगः संजात शब्दः प्रथमा विभक्तिः एकवचनं। ऐसे बोलते हुए उन दोनों में झगड़ा उत्पन्न हुआ। तावन्योन्यं महतावेशेन आभ्यद्रवतां नखैर्दन्तैश्च केशानलुञ्चतां परस्परस्य। तौ सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः द्विवचनं अन्योन्यम् अकारान्तः पुल्लिंगः अन्योन्य शब्दः द्वितीया विभक्तिः एकवचनं महतावेशेन महता तकारान्तः पुल्लिंगः महत् शब्दः तृतीया विभक्तिः एकवचनम् आवेशेन अकारान्तः पुल्लिंगः आवेशशब्दः तृतीया विभक्तिः एकवचनम् अभ्यद्रवताम् अभिपूर्वक द्रुगतिस्थैर्ययोः धातुः लङ्लकार प्रथमपुरुषः द्विवचनं नखैः अकारान्तः पुल्लिंगः नखशब्दः तृतीया विभक्तिः बहुवचनं दन्तैः अकारान्तः पुल्लिंगः दन्तशब्दः तृतीया विभक्तिः बहुवचनं च अव्ययः केशान् अकारान्तः पुल्लिंगः केशशब्दः द्वितीया विभक्तिः बहुवचनम् अलुञ्चतां लुञ्च अपनयने धातुः लङ्लकार प्रथमपुरुषः द्विवचनं परस्परस्य अकारान्तः पुल्लिंगः परस्परशब्दः षष्ठी विभक्तिः एकवचनं।
महता विशेषणम आवेशेन विशेष्यः। वे दोनों एक दूसरे को बहुत क्रोध से मारे और नाखून और दांतों के द्वारा एक दूसरे के बाल उखाड़े। दारुणम द्वंद्वयुद्धम समभवत तयोः घोरश्च घुरघुरध्वनिः। दारुणम अकारान्तः नपुंसकलिंग दारुण शब्दः प्रथमा विभक्तिः एकवचनं। द्वंद्वयुद्धम अकारान्तः पुल्लिंगः द्वंद्वयुद्ध शब्दः प्रथमा विभक्तिः एकवचनं। समभवत समपूर्वक भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तयोः सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः द्विवचनं। घोरः अकारान्तः पुल्लिंगः घोर शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः घुरघुरध्वनिः इकारान्तः पुल्लिंगः घुरघुरध्वनि शब्दः प्रथमा विभक्तिः एकवचनं। दारुणं विशेषणं द्वंद्वयुद्धं विशेष्यः। घोरः विशेषणं घुरघुरध्वनिः विशेष्यः। घुरघुरश्चासो ध्वनिश्च घुरघुरध्वनिः। उन दोनों में भयंकर द्वंद्वयुद्ध हुआ और भयंकर घुरघुर ध्वनि। तम आकर्ण्य वृक्षस्थः कोऽपि वानरोऽवतीर्यावदत्। तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं। आकर्ण्य अव्ययः। वृक्षस्थः अकारान्तः पुल्लिंगः वृक्षस्थ शब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः। वानरः अकारान्तः पुल्लिंगः वानर शब्दः प्रथमा विभक्तिः एकवचनम्। अवतीर्य अव्ययः। अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। वृक्षस्थः कः विशेषणे वानरः विशेष्यः। वृक्षे तिष्ठति इति वृक्षस्थः। उसको सुनकर वृक्ष में स्थित कोई वृक्ष पर बैठा हुआ कोई बंदर उतरकर बोला, किमर्थं भो युध्यते युवाभ्याम। किमर्थम अव्ययः। भो अव्ययः। युध्यते युद्ध संप्रहारे धातुः लट् लकार प्रथमपुरुषः एकवचनं। युवाभ्याम सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः द्विवचनं। तुम दोनों के द्वारा किस लिए युद्ध किया जा रहा है। माम एवं कुरुतम कलहम। मा अव्ययः एवं अव्ययः। कुरुतम डुक्रिय करणे धातुः लोट् लकार मध्यम पुरुषः द्विवचनं। कलहम अकारान्तः पुल्लिंगः कलह शब्दः द्वितीया विभक्तिः एकवचनं। नहीं नहीं ऐसे झगड़ा मत करो। अहम निर्णयामि युवयोर विवादम। अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। निर्णयामि निर उपसर्गपूर्वक णीय प्रापणे धातुः लट् लकार उत्तम पुरुषः एकवचनं। युवयोः सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः द्विवचनं। विवादम् अकारान्तः पुल्लिंगः विवाद शब्दः द्वितीया विभक्तिः एकवचनं। मैं तुम दोनों की विवाद का निर्णय करता हूँ। पश्यतमेतां मे सूक्ष्मां तुलां। पश्यतम दृश्य प्रेक्षणे धातुः लोट् लकार मध्यम पुरुषः द्विवचनं। एतां सर्वनाम स्त्रीलिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। सूक्ष्मां आकारान्तः स्त्रीलिंगः सूक्ष्मा शब्दः द्वितीया विभक्तिः द्विवचनं। तुलाम आकारान्तः स्त्रीलिंगः तुला शब्दः द्वितीया विभक्तिः द्विवचनं। एतां सूक्ष्मां विशेषणे तुलां विशेष्यः। देखो मेरे इस सूक्ष्म तुला को। निपुणश्चाहं न्यायाध्यक्षः इति। निपुणः अकारान्तः पुल्लिंगः निपुण शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। न्यायाध्यक्षः अकारान्तः पुल्लिंगः न्यायाध्यक्ष शब्दः प्रथमा विभक्तिः एकवचनम्। इति अव्ययः। और मैं निपुण न्यायाध्यक्ष हूँ ऐसा। ततस्तौ मार्जारौ कलहान् निवृत्तौ स्थापितवन्तौ कपेस्तुलापात्रयोर् मोदकांशौ। ततः अव्ययः। तौ सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः द्विवचनं। मार्जारौ अकारान्तः पुल्लिंगः मार्जार शब्दः
प्रथमा विभक्तिः द्विवचनं कलहात् अकारान्तः पुल्लिङ्गः कलह शब्दः पंचमी विभक्तिः एकवचनं निवृत्तौ अकारान्तः पुल्लिङ्गः निवृत्तशब्दः प्रथमा विभक्तिः द्विवचनं स्थापितवन्तौ तकारान्तः पुल्लिङ्गः स्थापितवत् शब्दः प्रथमा विभक्तिः द्विवचनं कपेः इकारान्तः पुल्लिङ्गः कपि शब्दः षष्ठी विभक्तिः एकवचनं तुलापात्रयोः अकारान्तः नपुंसकलिङ्ग तुलापात्रशब्दः षष्ठी सप्तमी विभक्तिः द्विवचनं मोदकांशौ अकारान्तः पुल्लिङ्गः मोदकांशशब्दः द्वितीया विभक्तिः द्विवचनं तौ विशेषणं मार्जारौ विशेष्यः निवृत्तौ स्थापितवन्तौ विशेषणे मार्जारौ विशेष्यः तुलायाः पात्रं तुलापात्रं तयोः तुलापात्रयोः मोदकस्य अंशः मोदकांशः तौ मोदकांशौ। उसके बाद वे दोनों बिल्ले झगड़े से निवृत्त हुए। बंदर के तुला पात्रों में लड्डू के टुकड़ों को रखा। एकतरं पात्रम अधो गच्छत् दृष्ट्वा स न्यायप्रियो वंचको अभाषत। एकतरम अकारान्तः अकारान्तः नपुंसकलिङ्ग एकतर शब्दः द्वितीया विभक्तिः एकवचनं पात्रम अकारान्तः नपुंसकलिङ्ग पात्रशब्दः द्वितीया विभक्तिः एकवचनम् अधः अव्ययः गच्छत् तकारान्तः नपुंसकलिङ्ग गच्छत् शब्दः द्वितीया विभक्तिः एकवचनं दृष्ट्वा अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं न्यायप्रियः अकारान्तः पुल्लिङ्गः न्यायप्रिय शब्दः प्रथमा विभक्तिः एकवचनं वंचकः अकारान्तः पुल्लिङ्गः वंचक शब्दः प्रथमा विभक्तिः एकवचनम् अभाषत भाषव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम् एकतरं विशेषणं पात्रं विशेष्यः गच्छत् विशेषणं न्यायप्रियः विशेषणं वंचकः विशेष्यः। द्वयोर्मध्ये एकः एकतरः एकतरं वंचयते इति वंचकः। उन दोनों में से एक पात्र नीचे जाता हुआ देखकर वह न्यायप्रिय ठग बोला, सत्यमेव असमानो शकलावेतौ। सत्यम अकारान्तः नपुंसकलिङ्ग सत्य शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः असमानौ अकारान्तः पुल्लिङ्गः असमान शब्दः प्रथमा विभक्तिः द्विवचनं शकलौ अकारान्तः पुल्लिङ्गः शकल शब्दः प्रथमा विभक्तिः द्विवचनम् एतौ सर्वनाम पुल्लिङ्ग एतत् शब्दः प्रथमा विभक्तिः द्विवचनम् असमानौ एतौ विशेषणे शकलौ विशेष्यः। सत्य ही ये दोनों टुकड़े समान नहीं। एषः गुरुरन्यश्च लघुः। एषः सर्वनाम पुल्लिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं गुरुः उकारान्तः पुल्लिङ्गः गुरुशब्दः प्रथमा विभक्तिः एकवचनम् अन्यः सर्वनाम पुल्लिङ्ग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः लघुः उकारान्तः पुल्लिङ्गः लघुशब्दः प्रथमा विभक्तिः एकवचनम् एषः विशेषणं गुरुः विशेष्यः अन्यः विशेषणं लघुः विशेष्यः। यह बड़ा और दूसरा छोटा। भवतु समानौ विधास्यामि। भवतु भूसत्तायां धातुः लोट् लकार प्रथमपुरुषः एकवचनं समानौ अकारान्तः पुल्लिङ्गः समानशब्दः द्वितीया विभक्तिः द्विवचनं विधास्यामि विपूर्वक लुधाय धारणपोषणयोः धातुः लृट् लकार उत्तमपुरुषः एकवचनं होवे समान रखता हूँ। इत्युक्त्वा गरीयसो भागात् कियानप्यंशस्तेन सत्वरं दशनैश्छिन्नो ग्रसितश्च इति अव्ययः उक्त्वा अव्ययः गरीयसः सकारान्तः पुल्लिङ्गः गरीयस् शब्दः पंचमी विभक्तिः एकवचनं भागात् अकारान्तः पुल्लिङ्गः भागशब्दः पंचमी विभक्तिः एकवचनं कियान् तकारान्तः पुल्लिङ्गः कियत् शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः अंशः अकारान्तः पुल्लिङ्गः अंशशब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं सत्वरम् अव्ययः दशनैः अकारान्तः पुल्लिङ्गः दशनशब्दः तृतीया विभक्तिः बहुवचनं छिन्नः अकारान्तः पुल्लिङ्गः छिन्नशब्दः प्रथमा विभक्तिः एकवचनं ग्रसितः अकारान्तः पुल्लिङ्गः ग्रसितशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः
गरीयसः विशेषणं भागात् विशेष्यः। कियान् विशेषणम् अंशः विशेष्यः। छिन्नः ग्रसितः विशेषणे। अयमनयोरतिशयेन गुरुः गरीयान् तस्मात् गरीयसः। किं परिमाणमस्य इति कियान्। ऐसा कहकर उसके द्वारा बड़े टुकड़े से कुछ अंश दांतों के द्वारा काटा गया और खा लिया गया। पुनरपि तुलाम उद्धृत्य स निर्णेता सानंदम अब्रवीत। पुनः अव्ययः अपि अव्ययः। तुलाम आकारान्तः स्त्रीलिंगः तुला शब्दः द्वितीया विभक्तिः एकवचनम् उद्धृत्य अव्ययः। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं निर्णेता। ऋकारान्तः पुल्लिंगः निर्णेतृ शब्दः प्रथमा विभक्तिः एकवचनं सानंदम् अव्ययः। अब्रवीत ब्रूयं व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। निर्णयं करोति इति निर्णेता। आनंदेन सह सानंदम। फिर भी वह नेता तुला को उठाकर आनंद से बोला, अये अयम द्वितीयो भागो अधुना भूयां जातः। अये अव्ययः अयम सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं द्वितीयः अकारान्तः पुल्लिंगः द्वितीय शब्दः प्रथमा विभक्तिः एकवचनं भागः अकारान्तः पुल्लिंगः भागशब्दः प्रथमा विभक्तिः एकवचनं अधुना अव्ययः भूयान् सकारान्तः पुल्लिंगः भूयस् शब्दः प्रथमा विभक्तिः एकवचनं जातः अकारान्तः पुल्लिंगः जातशब्दः प्रथमा विभक्तिः एकवचनम्। अयं द्वितीयः विशेषणे भागः विशेष्यः। भूयान् जातः विशेषणे। अब यह दूसरा भाग बड़ा हो गया। नैतद्युक्तमिति न अव्ययः एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं युक्तम् अकारान्तः नपुंसकलिंग युक्त शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। यह युक्त नहीं ऐसा। तस्मात् द्वितीयात् भागात् कियानप्यंशस्तेन द्रुततरं दशनैश्छिन्नो ग्रसितश्च। तस्मात् सर्वनाम पुल्लिंग तत्शब्दः पंचमी विभक्तिः एकवचनं द्वितीयात् अकारान्तः पुल्लिंगः द्वितीय शब्दः पंचमी विभक्तिः एकवचनं भागात् अकारान्तः पुल्लिंगः भागशब्दः पंचमी विभक्तिः एकवचनं कियान् तकारान्तः पुल्लिंगः कियत् शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः अंशः अकारान्तः पुल्लिंगः अंशशब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं द्रुततरम् अकारान्तः नपुंसकलिंग द्रुततर शब्दः द्वितीया विभक्तिः एकवचनं दशनैः अकारान्तः पुल्लिंगः दशन शब्दः तृतीया विभक्तिः बहुवचनं छिन्नः अकारान्तः पुल्लिंगः छिन्न शब्दः प्रथमा विभक्तिः एकवचनं ग्रसितः अकारान्तः पुल्लिंगः ग्रसित शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। तस्मात् विशेषणं तस्मात् द्वितीयात् विशेषणे भागात् विशेष्यः। कियान् विशेषणम् अंशः विशेष्यः। छिन्नः ग्रसितः विशेषणे। उस दूसरे भाग से कुछ अंश उसके द्वारा शीघ्र दांतों के द्वारा काटा गया और खा लिया गया। अनेन क्रमेण द्वयोरपि भागयोर बह्वंशो भक्षितस्तेन वानरेण। अनेन सर्वनाम पुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनं क्रमेण अकारान्तः पुल्लिंगः क्रमशब्दः तृतीया विभक्तिः एकवचनं द्वयोः सर्वनाम पुल्लिंग द्विशब्दः षष्ठी विभक्तिः द्विवचनम् अपि अव्ययः भागयोः अकारान्तः पुल्लिंगः भागशब्दः षष्ठी विभक्तिः द्विवचनं बह्वंशः अकारान्तः पुल्लिंगः बह्वंश शब्दः प्रथमा विभक्तिः एकवचनं भक्षितः अकारान्तः पुल्लिंगः भक्षित शब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं वानरेण अकारान्तः पुल्लिंगः वानर शब्दः तृतीया विभक्तिः एकवचनम्। अनेन विशेषणं क्रमेण विशेष्यः। द्वयोः विशेषणं भागयोः विशेष्यः। भक्षितः विशेषणं बह्वंशः विशेष्यः। तेन विशेषणं वानरेण विशेष्यः। इस क्रम से उस बंदर के द्वारा उन दोनों भी भागों का बहुत सारा अंश खा लिया गया। तुला पात्रे अल्पमेवावशिष्टं वीक्ष्य चिंताकुलौ तौ बिडालो प्रार्थयेतां तम न्यायाध्यक्षम्। तुला पात्रे अकारान्तः नपुंसकलिंग तुला पात्र शब्दः सप्तमी विभक्तिः एकवचनं
अल्पम् अकारान्तः पुल्लिङ्गः अल्पशब्दः द्वितीया विभक्तिः एकवचनम् एव अव्ययः अवशिष्टम् अकारान्तः पुल्लिङ्गः अवशिष्टशब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः चिन्ताकुलौ अकारान्तः पुल्लिङ्गः चिन्ताकुलशब्दः प्रथमा विभक्तिः द्विवचनं तौ सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः द्विवचनं बिडालौ अकारान्तः पुल्लिङ्गः बिडालशब्दः प्रथमा विभक्तिः द्विवचनं प्रार्थयेताम् प्रपूर्वक अर्थ उपयाच्यायां धातुः लङ्लकार प्रथमपुरुषः द्विवचनं तं सर्वनामपुल्लिङ्गः तत् शब्दः द्वितीया विभक्तिः एकवचनं न्यायाध्यक्षम् अकारान्तः पुल्लिङ्गः न्यायाध्यक्षशब्दः द्वितीया विभक्तिः एकवचनम् अल्पं विशेषणम् अवशिष्टं विशेष्यः चिन्ताकुलौ तौ विशेषणे बिडालौ विशेष्यः तं विशेषणं न्यायाध्यक्षं विशेष्यः चिन्तया आकुलः चिन्ताकुलः तौ चिन्ताकुलौ तुला पात्र में थोड़ा ही बचा हुआ देखकर चिंता से व्याकुल वे दोनों बिल्ले उस न्यायाध्यक्ष से प्रार्थना किए। दीयतां भो तदेवावाभ्यां दीयतां लुदाय दाने धातुः कर्मणि लोट लकार प्रथमपुरुषः एकवचनं भो अव्ययः तत् सर्वनाम नपुंसकलिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः आवाभ्यां सर्वनाम युष्मत् शब्दः सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः द्विवचनम् वह ही हम दोनों को दिया जाना चाहिए। आवां संतुष्टौ भवतां निर्णयेन इति आवां सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः द्विवचनं संतुष्टौ अकारान्तः पुल्लिङ्गः सन्तुष्टशब्दः प्रथमा विभक्तिः द्विवचनं भवतां सर्वनाम पुल्लिङ्ग भवतु शब्दः षष्ठी विभक्तिः बहुवचनं निर्णयेन अकारान्तः पुल्लिङ्गः निर्णयशब्दः तृतीया विभक्तिः एकवचनम् इति अव्ययः। हम दोनों आपके निर्णय से संतुष्ट हुए। ततः सः कपिरवदत् ततः अव्ययः सः सर्वनाम पुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनं कपिः इकारान्तः पुल्लिङ्गः कपिशब्दः प्रथमा विभक्तिः एकवचनम् अवदत् वदव्यक्तायां वाचे धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः विशेषणं कपिः विशेष्यः। उसके बाद वह बंदर बोला साधु साधु उक्तं युवाभ्यां साधु उकारान्तः नपुंसकलिङ्गः साधु शब्दः प्रथमा विभक्तिः एकवचनम् उक्तम् अकारान्तः नपुंसकलिङ्गः उक्तशब्दः प्रथमा विभक्तिः एकवचनं युवाभ्यां सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः द्विवचनं तुम दोनों के द्वारा ठीक कहा गया। दीयतां तर्हि किंचित् वेतनमस्मभ्यम् एतत् परिश्रमस्य दीयतां दुदाय दाने धातुः कर्मणि लोट लकार प्रथमपुरुषः एकवचनं तर्हि अव्ययः किंचित् अव्ययः वेतनम् अकारान्तः नपुंसकलिङ्ग वेतनशब्दः प्रथमा विभक्तिः एकवचनम् अस्मभ्यं सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः बहुवचनम् एतत् परिश्रमस्य अकारान्तः पुल्लिङ्गः एतत् परिश्रमशब्दः षष्ठी विभक्तिः एकवचनम् एतत् चासो परिश्रमश्च एतत् परिश्रमः तस्य एतत् परिश्रमस्य। तो कुछ वेतन इस परिश्रम का मुझे दिया जाना चाहिए। अवशिष्टौ मोदकस्यैतौ खण्डौ वेतनमस्माकं भवितुमर्हत इति अवशिष्टौ अकारान्तः पुल्लिङ्गः अवशिष्टशब्दः प्रथमा विभक्तिः द्विवचनं मोदकस्य अकारान्तः पुल्लिङ्गः मोदकशब्दः षष्ठी विभक्तिः एकवचनम् एतौ सर्वनामपुल्लिङ्गः एतत् शब्दः प्रथमा विभक्तिः द्विवचनं खण्डौ अकारान्तः पुल्लिङ्गः खण्डशब्दः प्रथमा विभक्तिः द्विवचनं वेतनम् अकारान्तः नपुंसकलिङ्गः वेतनशब्दः प्रथमा विभक्तिः एकवचनम् अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं भवितुम् अव्ययः अर्हत अर्ह पूजायां धातुः लट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। बचे हुए ये दोनों लड्डू के टुकड़े मेरा वेतन हो सकता है ऐसा। तत्क्षणमेव स न्याय निपुणस्तौ मोदकांशौ अग्रसत तुलां च गृहीत्वा तरुशिखरमुदप्लवत। तत्क्षणम्
अकारान्तः पुल्लिङ्गः तत्क्षण शब्दः द्वितीया विभक्तिः एकवचनम् एव अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं न्यायनिपुणः अकारान्तः पुल्लिङ्गः न्यायनिपुणः शब्दः प्रथमा विभक्तिः एकवचनं तौ सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः द्विवचनं मोदकांशौ अकारान्तः पुल्लिङ्गः मोदकांशशब्दः द्वितीया विभक्तिः द्विवचनम् अग्रसत ग्रसु अदने धातुः लङ् लकार प्रथमपुरुषः एकवचनं तुलाम् आकारान्तः स्त्रीलिङ्गः तुलाशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः गृहीत्वा अव्ययः तरुशिखरम् अकारान्तः पुल्लिङ्गः तरुशिखरशब्दः द्वितीया विभक्तिः एकवचनम् उदप्लवत उत्पूर्वक प्लुङ्गतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं सः विशेषणं न्यायनिपुणः विशेष्यः तौ विशेषणं मोदकांशौ विशेष्यः न्याये निपुणः न्यायनिपुणः तरोः शिखरः तरुशिखरः तं तरुशिखरम् उसी क्षण वह न्याय निपुण उन दोनों लड्डू के टुकड़ों को खा लिया और तुला को लेकर पेड़ के शिखर पर चढ़ा। तेन विषण्णौ तौ बिडालौ परस्परं निन्दन्तौ यत्र कुत्रापि निर्गतौ तेन सर्वनाम नपुंसकलिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं विषण्णौ अकारान्तः पुल्लिङ्गः विषण्णशब्दः प्रथमा विभक्तिः द्विवचनं तौ सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः द्विवचनं बिडालौ अकारान्तः पुल्लिङ्गः बिडालशब्दः प्रथमा विभक्तिः द्विवचनं परस्परम् अकारान्तः पुल्लिङ्गः परस्परशब्दः द्वितीया विभक्तिः एकवचनं निन्दन्तौ तकारान्तः पुल्लिङ्गः निन्दत् शब्दः प्रथमा विभक्तिः द्विवचनं यत्र अव्ययः कुत्र अव्ययः अपि अव्ययः निर्गतौ अकारान्तः पुल्लिङ्गः निर्गतशब्दः प्रथमा विभक्तिः द्विवचनं विषण्णौ तौ निन्दन्तौ निर्गतौ विशेषणानि बिडालौ विशेष्यः उससे दुखी वे दोनों बिल्ले एक दूसरे की निंदा करते हुए जहाँ कहीं चले गए इति नवमः पाठः।